शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्विततरत्ताशेषविघ्नस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्म प्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषविचक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुगाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुगाव पुत्रेति तन्मयतयोतरवो विनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकमध्यात्मकं मददते सदां तमोदं संसारिणां करुणयाक पुराणगुह्यं तं व्याससूनमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लक्ष्यते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदै साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म वासदां पुरतो मम बोधै महद्भिर्य इदा पुरो विभुर्निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृषेष्ठ भगवान् वजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेदवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः अध एकादशोऽध्यायः ब्राह्मण उवाच अकोविदकोविदवादवादान् वदस्य दोनादिविदां वरिष्ठः न सूरयो हि व्यवहारमेनं तत्त्वापमर्शेण सहामनन्दी तदैव राजन् उरुगार्हमेद विधानविद्योरुविजृम्भिदेषु न वेदवादेषु हि तत्त्वबाधः प्रायेण शुद्धोऽनुचकास्तितादुः न तस्य तत्त्वग्रहणाय साक्षात् वरीयसीरभिवाज समासन् स्वप्ने निरुक्त्या ग्रहमेधि सौख्यं न यस्य हेयानुमिदं स्वयं स्यात् यावन्मनोरजसा पुरुषस्य सत्त्वेन वा तमसा वानुरुद्धं चेदोभिराकूतिभिरानोदि निरङ्कुशं कुशलं चेतरं वा सवासनात्मा विषयोपरक्तो गुणप्रवाको विकृतः षोडशात्मा बिभ्रत्प्रदङ्नामभिरूपवेदम् अन्तर्बहिष्त्वं च पुरैस्तनोति दुःखं सुखं व्यतिरिक्तं च तीव्रं कालोपपन्नं फलमाव्यनक्ति आलिङ्ग्यमाया रचितान्तरात्मा स्वदेहिनं संसृतिचक्रकूटः तावानयं व्यवकार सदाभिः क्षेत्रज्ञः साक्ष्यो भवति स्थूलसूक्ष्मः तस्मान्मनोलिङ्गम् अधोपसन्दन्ति गुणागुणत्वस्य परापरस्य गुणानुरक्तं व्यवसान जन्दोः क्षेमाय नर्गुण्यम् अधो मनः स्यात् यदा प्रदीपो कृतवर्तिम् अश्नन् शिखासधूमा भजति ह्यन्यदा स्वम् पदं तदा गुणकर्मानुबद्धं वृत्तिर्मनश्रयतेऽन्यत्र तत्त्वम् एकादशासन्मनसो हि वृत्तय आकूतय पञ्चदियोऽभिमानः मात्राणि कर्माणि पुरं च तासां वदन्ति हैकादशवीरभूमिः गन्धाकृति स्पर्शरसश्रवांसि विसर्गरत्यर्थ्यद्विजल्पशिल्पाकाम् एकादशं स्वीकरणं ममेदि शय्यामकं द्वादशमेक आहुः द्रव्यस्वभावाशय कर्मकालै एकादशामि मनसो विकाराका सहस्रशदशकोटिशश्च क्षेत्रज्ञदो न मिदो न त्वत्स्वतस्युः क्षेत्रज्ञ एदा मनसो विभूते जीवस्य माया रचितस्य नित्याः आविर्हिता क्वापि तिरोहिताश्च शुद्धो विचष्टे ह्यविश्विद्धकर्तुः क्षेत्रज्ञ आत्मा पुरुषः पुराणः साक्षात् स्वयं ज्योतिरजः परेशः नारायणो भगवान् वासुदेवः स्वमाययात्मन्यवदीयमानः यदा निलस्तावरजङ्गमानाम् आत्मस्वरूपेऽभिष्ट ईशेत् एवं परो भगवान् वासुदेवः क्षेत्रज्ञ आत्मदेवं मनुप्रविष्टः न यावदेतां तन्नु बृन्द नरेन्द्र विदूयमायां वयुनोदयेन
विमुक्तसङ्गो जितष्टः सप्तनो वेदात्मतत्त्वं भ्रमतीह तावत् न यावदेदात्मन आत्मलिङ्गं संसारदापावपनं जनस्य यच्चोगमोहा अयलोगलोभ वैरानुबद्धं ममदां विदत्ते भाद्रव्यमेनं तद् अबब्रवीर्यम् उवैक्षया आद्येदिद अप्रमत्तः गुरोर्हरे शरणोपासनास्त्रो जहिव्यलीगं स्वयमात्ममोक्षम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ब्राह्मणरघुगण संवादे एकादशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। थैंक यू।